अथ नवमोऽध्यायः। सूत उवाच इति भीतप्रजाद्रोहात् सर्वधर्मविवित्सया ततो विनशनं प्रागाद् यत्र देवव्रतोपतत् तदा ते भ्रातरः सर्वे सदश्वैः सुवर्णभूषितः अन्वगच्छन् रथैर्विप्रा व्यासधौम्यादयस्तथा भगवानपि विप्रर्षे रथेन स धनञ्जयः सतैर्व्यरोचता नृपः कुबेर इव गुह्यकैः दृष्ट्वा निपतितं भूमौ दिव्यश्रुतमिवामरं प्रणेमुः पाण्डवा भीष्मं सानुगाः सहचक्रिणा तत्र ब्रह्मर्षयः सर्वे देवर्षयश्च सत्तम राजर्षयश्च तत्रासन् द्रष्टुं भरतपुङ्गवम् पर्वतो नारदो धौम्यो भगवान् बादरायणः बृहदश्वो भरद्वाजः स शिष्यो रेणुकासुतः वसिष्ठ इन्द्रप्रमद स्त्रीतो गृत्समदोश्रितः कक्षीवान् गौतमोऽत्रिश्च कौशिकोऽथ सुदर्शनः अन्ये च मुनियो ब्रह्मन् ब्रह्मरातादयो मलाः शिष्यैरुपेता आजग्मुः कश्यपाङ्गिरसादयः तान् समेतान् महाभाग नुपलभ्य वसुत्तमः पूजयामास धर्मज्ञो देशकालविभागवित् कृष्णं च तत्प्रभावज्ञ आसीनं जगदीश्वरं हृदिस्थं पूजयामास मायोपात्तविग्रहं पाण्डुपुत्रानुपासीनान् प्रश्रय प्रेमसङ्गतान् अभ्यातष्टानुरागास्त्रैरन्धीभूतेन चक्षुषा अहो कष्टमयोऽन्यायं यद्यूयं धर्मनन्दनाः जीवितुं नारथ क्लिष्टं विप्रधर्माच्युताश्रयाः संस्थितेर्तिरथे पाण्डौ वृथा बालप्रजावधूः युष्मत्कृते बहून् क्लेशान् प्राप्ता तो कवतीमुः सर्वं कालकृतं मन्ये भवतां च यदप्रियं सपालो यद्वशे लोको वायोरिव घ्नावलिः यत्र धर्मसुतो राजा गदापाणिर्वृकोधरः कृष्णो स्त्रीपाण्डिवं चापं सुहृत्कृष्णस्ततो विपत् न यस्य कर्हि चिद्राजन् पुमान् वेद विदित्सितं यद्विज्जिज्ञासया युक्ता मुह्यन्ति कवयोऽपि तस्मादिदं दैवतन्त्रं व्यवस्य भरतर्षभ तस्यानो विहितो नाथ पाहि प्रजाः प्रभुः एष वै भगवान् साक्षात् आद्यो नारायणः पुमान् मोहयन्मायालोकं गूढश्चरति विष्णुषु अस्यानुभावं भगवान् वेदगुह्यतं शिवः देवर्षि नारदः साक्षात् भगवान् कपिलो नृप यं मन्यसे मातुलेयं प्रियं मित्रं सुहृत्तमम् अकरोः सचिवं दूतं सौरिदादथ सारथिं सर्वात्मनः समदृशो यद्वयस्यानहङ्कृते तत्कृतं मतिवैषम्यं निरवद्यस्य न क्वचित् तथाप्येकान्तभक्तेषु पश्य भूपानुकम्पितं यन्मे संस्त्यजतः साक्षात् विष्णो दर्शनमागतः भक्त्या वेश्मनो यस्मिन् वाचा यन्नाम कीर्तयन् त्यजन् कलेवरं योगी मुच्यते कामकर्मभिः सदैव देवो भगवान् प्रतीक्षतां कलेवरां यावदिदं हिनोम्यहम् प्रसन्नहासा ऋणलोचनोल्लसन् मुखाम्बुजो ध्यानपथश्चतुर्भुजः सूत उवाच युधिष्ठिरस्तदाकर्ण्य शयानं सरपञ्जरे अपृच्छद्विविधान् धर्मा ऋषीणां चानुशृण्वतां पुरुषस्वभावविहितान् यथा वर्णं यथाश्रमं वैराग्यरागोपाधिभ्यः माम्नातो भयलक्षणान् दानधर्मान् राजधर्मान् मोक्षधर्मान् विभागशः स्त्रीधर्मान् भगवद्धर्मान् समासव्यासयोगतः धर्मार्थकाममोक्षाश्च सहोपायान् यथा मुने नानाख्येनातिहासेषु वर्णयामास तत्त्ववित् धर्मं प्रवदतस्तस्य स कालः प्रत्युपस्थितः यो योगिनश्छन्दमृत्योर्वाञ्छितस्तुत्तरायणः तदोपसंहृत्य गृहसहस्रणिर्विमुक्तसङ्गं मन आदिपुरुषे कृष्णे लसत्पीठपटे चतुर्भुजे पुरस्थिते मीलददृग्व्यधारयत् विशुद्धया धारणया हताशुभस्तदीक्षयेवाशु गतायुधव्यथः निर्वृत्र सर्वेन्द्रियवृत्तिविभ्रमस्तुष्टावजन्यं विसृजन् जनार्दनं श्रीभीष्मोवाच इति मतिरुपकल्पिता वितृष्णा भगवति सात्वतपुङ्गवे विभुम्नि स्वमुखमुपगते क्वचिद् विभर्तुं प्रकृतिमुपेयसि यद्भवप्रवाह त्रिभुवनकमनं तमालवर्णं रविकरगौरवराम्बरं दधाने वपुरलककुलावृताननाब्जं विजयसखेरतिरस्तूर्मेण वद्य युधितुरगरजो विधूम्रविश्वक् कचलुलितश्रमवार्यलङ्कृतास्ये मम निशितशरे विविद्यमान त्वचि विलत्सत्कवचेस्तु कृष्ण आत्मा तपदि सखिवचो निशम्यवध्ये निजपरयोर्बलयोरथं विनिवेश्य स्थितवती परसनैकायुरक्ष्णा हृतवती पार्थसखेरथिर्ममास्तु व्यवहितपृतनामुखं निरीक्ष्य स्वजनवधाद्विमुखस्य दोषबुद्ध्या कुमतिमहरदात्मविद्यया यः चरणरतिः परमस्य तस्य मेस्तु स्वनिगममपहाय मत्प्रतिज्ञा मृतमधिकर्तु
वप्लुतो रथस्थः धृतिरथचरणोऽभेयाचलद्गुर् हरिर्वहन्तुमिभं गतोत्तरीयः क्षितविशिखहतो विशीर्णदंशः शतजपरिप्लुत आततायिनो मे प्रसभमभिससार मध्वदार्थं स भवतु मे भगवान् गतिर्मुकुन्दः विजयरथकुटुम्बे आततोत्रे धृतहयं रश्मिनी तच्छ्रीरेक्षणीये भगवति रतिरस्तु मे मुमूर्षो यमिह निरीक्षहता गतः स्वरूपं ललितगतिविलास वल्गुहास प्रणयनिरीक्षण कल्पितोरुमानाः कृतमनुकृतवत्य उन्मदान्धाः प्रकृतिमगन् किल यस्य गोपवध्वः मुनिगणनृपवर्य सङ्कुलिन्तः सदसि युधिष्ठिर राजसूय येषाम् अर्हणमुपपेद ईक्षणीयो मम दृशिगोचर एष आविरात्मा तमिममहमजं शरीरभाजां हृदिहृदिधिष्ठितमात्मकल्पितानां प्रतिदृश्यमिव नैकधार्कमेकं समाधिगतोऽस्मि विधूतभेदमोहः। सूत उवाच कृष्णम् एवं भगवती मनोवाग्दृष्टिवृत्तिभिः आत्मन्यात्मानमावेश्य सोऽन्तः श्वास उपारमात् सम्पद्यमानमाज्ञाय भीष्मं ब्रह्मणि निष्कले सर्वे बभूवुस्ते तूष्णीं वयांसि वदिनात्यये तत्र दुन्दुभयो नेदुर्देवमानववादिताः ससंशुः साधवो राज्ञां खात्पेतुः पुष्पवृष्टयः तस्य निर्हरणादीनि सम्परे तस्य भार्गव युधिष्ठिर कारयित्वा मुहूर्तं दुःखितोऽभवत् तुष्टो गुरुमुनयोरिष्टः कृष्णं तत्कुह्यनामभिः ततस्ते कृष्णहृदय स्वाश्रमान् प्रययुः पुनः ततो युधिष्ठिरो गत्वा सह कृष्णो गजाभ्यं पितरं सान्त्वयामास गान्धारीं च तपस्विनीं पित्रा चानुमतो राजा आसुदेवानुमोदितः चकार राज्यं धर्मेण पितृपैतामहं विभुः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे युधिष्ठिरराज्यप्रलम्भो नाम 9मोऽध्यायः। श्रीकृष्णार्पणमस्तु।